अहम् रुद्रे भरवसभिश्चराम्यहमादित्यैरुतविश्वदे वैः अहम् मित्रावरुणोभ बिभर्म्यहमिन्द्राग्नी अहमश्विनोभा अहम् सममाहनसम् बिभर्म्यहम् दष्टारमुदपोषणम् भगम् अहम् दधा मित्रविणम् हविष्मदे स

अमन्तपोमान्त उपक्षियन्ति श्रधिश्वदश्रद्धिमन्तमि अहमेव स्वदमिदम् वदामि जुष्टम् देवेऽभिरुतमानुषेभिः यम् कामजेतन्तमग्रम् कृणामिदम् ब्रह्माडन्तमृशन्तम् स्वमेधाम् अहम् हृद्राजधनुरातनामि ब्रह्मद्विशेषरमेहन्त ओ अहम् जनाजसमजम् कृणाम् जहञ्जावा आपृथिवी आविवेश अहम् स्वेऽपितरमस्य पार्थन्वमजा निरप्स्वा अन्तः समुद्रे ततोऽपि तिष्ठे भुवना न विश्वा तामोऽम् बर्ष्मणा पस्पृशामि अहमे बात इव प्रवाम् भुवनानि विश्वा परो दिव पर एनापृथिव्यै तावते महिना सम्बभो